इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका ऋचा झा। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वीय समकक्षेण इजराइलदेशीयेन बेंजामिन नेतन्याहू इत्यनेन सह वार्तां साधितवान्। प्रोक्तवान् च यत् भारतम् आतंकवादस्य कठोरतया स्पष्टरूपेण च निन्दां करोति। हमास आतंकिभिः देशं प्रविश्य आक्रमणस्य 3 दिवसानन्तरम् इजराइलदेशेन पुनरेकदा गजासीम्नि नियन्त्रणम् आकारितम्। रक्षामन्त्री राजनाथ सिंहः इटलीदेशीयेन रक्षामन्त्री गुइडो क्रोसेटो इत्यनेन सह वार्तां विहितवान्। उभौ नेतारौ देशयोर्मध्ये रक्षासहयोगं संवर्धयितुं रक्षासहभागितायामपि हस्ताक्षरं कृतवन्तौ। महिला सम्मान संचय प्रमाणपत्रस्य 23,200 अन्तर्गतं सम्पूर्ण देशे 18 लक्षाधिकाः वित्तकोशाः उद्घाटिताः। भारत सऊदी अरब देशौ नवीकरणीयोर्जा क्षेत्रे निवेशं प्रवर्धयितुं सहमतौ जातौ। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वीय समकक्षेण इजराइलदेशीयेन बेंजामिन नेतन्याहू इत्यनेन सह वार्तां साधितवान्। प्रोक्तवान् च यत् भारतम् आतंकवादस्य कठोरतया स्पष्टरूपेण च निन्दां करोति। श्रीमोदिना इजराइलदेशतः एकः दूरभाषः सन्देशः प्राप्तः। वार्तावधौ प्रधानमन्त्री इजराइलदेशे सञ्जाते आक्रमणे मृतान् व्रणितान् च जनान् प्रति संवेदनां प्रकटितवान्। हमास आतंकिभिः देशं प्रविश्य आक्रमणस्य 3 दिवसानन्तरमेव इजराइलदेशेन पुनरेकदा गजासीम्नि नियन्त्रणम् आकारितम्। इजराइलदेशस्य सैन्यबलं तेषु स्थानेषु भूमिगत विस्फोटकतत्त्वानि क्षेपितानि सन्ति यत्र प्रविश्य हमास आतंकवादिभिः आक्रमणं कृतम्। इजराइलस्य वार्तेयं हमासस्य स्थलेषु साम्प्रतिकस्य वाय्यवाक्रमणस्य अनन्तरम् आगता। इतः पूर्वं हमास इत्यनेन सञ्चेतितम् आसीत् यत् सूचनया विना यदि फलस्तीनस्य गृहाणि आक्रमणचिह्नितानि भविष्यन्ति तर्हि इजराइलदेशीयानां बन्धकानां वधो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्याम् एशिया द्वीपीय सम्बद्ध क्रीडासु सम्मिलितैः क्रीडकैः सह वार्तां कृतवान्। असौ नवदिल्ल्यां भव्योपलब्धौ एशियाई क्रीडकान् सम्बोधितवान्। सहैव भावी प्रतियोगिताभ्यः प्रेरणामपि प्रदत्तवान्। अवधेयं वर्तते यत् भारतेन एतासु क्रीडासु 7,100 पदकानि विजितानि, येषु 28 स्वर्णपदकानि सम्मिलितानि सन्ति। रक्षामन्त्री राजनाथ सिंहः ह्यः स्वीय आधिकारिक यात्रावधौ प्रथमे दिवसे इटली देशस्य रोमस्थे इटलीदेशीयेन रक्षामन्त्रिणा गुइडो क्रोसेटो इत्यनेन सह वार्तां विहितवान्। उभौ नेतारौ रक्षा प्रौद्योगिक सहभागितासु अवसरेषु चर्चां कृतवन्तौ। उभौ नेतारौ देशयोर्मध्ये रक्षा सहयोगं संवर्धयितुं रक्षा सहभागितायामपि हस्ताक्षरं कृतवन्तौ। श्री सिंहः इटली देशस्य रक्षोद्योगैः सह भारतीय नवाचाराणां संवर्धने अपि परामर्शं प्रख्यापितवान्। रक्षा मन्त्रालयानुसारि उभौ पक्षौ प्रशिक्षणे, सूचना विनिमयीकरणे, सामुद्रिकाभ्यासे, सुरक्षायां च चर्चां साधितवन्तौ। विभिन्नेषु विषयेषु रक्षाक्षेत्रे सहयोगस्य सहभागिता, सामुद्रिकक्षेत्रे जागरूकता, रक्षासूचनायाः आदानं प्रदानं च औद्योगिक सहयोगश्च सम्मिलिताः सन्ति। सहैव सहविकासः, सहोत्पादनं, संयुक्तोद्यमाश्च वर्तन्ते। महिला सम्मान संचय प्रमाणपत्रस्य 23,200 अन्तर्गतं सम्पूर्ण देशे 18 लक्षाधिकाः वित्तकोशाः उद्घाटिताः। सूचना मन्त्रालयानुसारि महिला सम्मान संचय प्रमाणपत्र योजना अस्य वर्षस्य अप्रैल मासस्य प्रथमे दिनाङ्के समारब्धा। इयं द्विवर्षात्मिकी योजना त्रैमासिक चक्रवृद्धि ऋणेन सह 7.5% निश्चितं ऋणं प्रददाति। योजनेयं आगामि 2 वर्षं यावत् उत वा 25,200 वर्षस्य मार्च मासस्य 31 दिनाङ्कं यावत् मानिता वर्तते। सूचना मन्त्रालयेन सूचितं यत् दिल्ल्याम् अस्याः योजनायाः अन्तर्गतं 5,400 कोटि रूप्यकाणां
63,000 वित्तकोशाः उद्घाटिताः। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री वरिष्ठ भाजपा नेता च अमित शाहः अद्य मध्याह्ने तेलंगाना राज्ये आदिलाबाद क्षेत्रे आयोजितायां एकस्यां नैर्वाचनिक जनसभायां भाजपा नैर्वाचनिकाभियानस्य शुभारम्भं कृतवान्। तेलंगाना विधानसभा निर्वाचनम् अग्रिमे मासे 30 दिनाङ्के भविष्यति। महिला बाल विकास मंत्री स्मृति ईरानी अद्य नवदिल्ल्यां बालेषु कुपोषणस्य प्रबन्धनाय नियमानां प्रारम्भं कृतवती। अयम् आंगनवाड़ी इत्यस्मिन् स्तरे कुपोषित बालानां परिचयाय प्रबन्धनाय च विस्तृत कार्यक्रमः अस्ति, यस्मिन् पोषण प्रबन्धने अनुवर्त्योपचारे च ध्यानं सम्मिलितो विद्यते। अवधेयं वर्तते यत् कुपोषणं तदा भवति यदा कस्यचित् जनस्य आहारे शरीरस्य समुचित कार्याय आवश्यक महत्वपूर्ण तत्त्वानां ऊर्जायाः च न्यूनतया भवति। एतेषु अल्पपोषणं येन कारणेन विकासः बाधितः भवति, अतिपोषणं च येन कारणेन स्थूलता आयाति। उभौ सम्मिलितौ स्तः। कुपोषित बालानां परिचयः तेषां च उपचाराभियान पोषणस्य द्वितीयचरणस्य अभिन्नम् अङ्गमस्ति। एतस्मिन् आयोजने देशस्य महिला बाल विकासस्य स्वास्थ्य विभागस्य च वरिष्ठाधिकारिणः भागं स्वीकुर्वन्ति। छत्तीसगढ़, मध्य प्रदेश, राजस्थान, तेलंगाना, मिजोरम राज्येषु विधानसभा निर्वाचनम् आगामी मासे भविष्यति। पञ्चराज्येषु मतगणना दिसंबर मासस्य 3 दिवसे भविष्यति। निर्वाचनायोगेन ह्यः पञ्चराज्येषु विधानसभा निर्वाचन कार्यक्रमाणां घोषणा कृता। मिजोरम राज्ये 40 सदस्यानां विधानसभासनेभ्यः मतदानम् आगामी मासस्य 7 दिनाङ्के एकस्मिन्नेव चरणे भविष्यति। एतस्य कृते एका अधिसूचना शुक्रवासरे प्रख्यापयिष्यते। छत्तीसगढ़ राज्ये 90 विधानसभासनेभ्यः प्रथमचरणाय मतदानम् अग्रिममासे 7 दिनाङ्के अपि च द्वितीयचरणाय मतदानम् अग्रिमे मासे 17 दिनाङ्के भविष्यति। प्रथमचरणाय अधिसूचना अस्मिन् मासे 13 दिनाङ्के अपि च द्वितीयचरणाय अधिसूचना अस्मिन्नेव मासे 21 दिनाङ्के प्रख्यापयिष्यते। मध्यप्रदेशे 30,200 आसनेभ्यः, राजस्थाने 200 आसनेभ्यः, तेलंगानायां च 19,000 विधानसभासनेभ्यः मतदानम् एकस्मिन्नेव चरणे भविष्यति। मध्यप्रदेशे नवंबर मासस्य 17 दिनाङ्के आयोक्ष्यमाणस्य मतदानस्य कृते अधिसूचना अस्मिन् मासे 21 दिनाङ्के प्रख्यापयिष्यते। अपरत्र राजस्थाने नवंबर 23 तिथौ आयोक्ष्यमाणस्य मतदानस्य कृते अधिसूचना अस्मिन् मासे 30 दिनाङ्के प्रख्यापयिष्यते। भारत सऊदी अरब देशौ नवीकरणीयोर्जा क्षेत्रे निवेशं प्रवर्धयितुं सहमतौ जातौ। ह्यः स्वीयः यात्रायाः द्वितीये दिवसे केन्द्रीय मन्त्री RK सिंहः रियाद राजधान्यां सऊदी निवेश मन्त्रिणा खालिद अल फलीह इत्यनेन सह द्विपाक्षिक चर्चां कृतवान्। श्री सिंहः सऊदी व्यापार निवेशकान् भारते सौरोर्जा, पवनोर्जा सदृशेषु नवीकरणीयोर्जा क्षेत्रेषु निवेशार्थम् आमन्त्रितवान्। इतः प्राक् श्री सिंहः प्रतिनिधिमण्डलेन सह रियाद नगरे सदीर सौरोर्जा संयन्त्रस्य यात्रां कृतवान्। विदेशमन्त्री डॉक्टर S जयशंकरः अद्यारभ्य 3-दिवसीय यात्रायां श्रीलङ्कादेशं प्रति यास्यति। कोलंबो नगरे डॉक्टर जयशंकरः श्वः 23तमस्य हिन्द महासागर संघस्य मन्त्रिपरिषदः उपवेशने भागं भजिष्यति। इति वार्ताः।